ओम श्री सूर्यदेवाय नमः। आदित्य द्वादश नाम स्तोत्रम्। एकचक्रो रथो यस्य दिव्यः कनकभूषणः। समे भवतु सुप्रीतः पंचहस्तो दिवाकरः। आदित्यः प्रथमं नामं द्वितीयं तु दिवाकरः। तृतीयं भास्करः प्रोक्तं चतुर्थं तु प्रभाकरः। पंचमं तु सहस्रांशुः षष्ठं चैव त्रिलोचनः। सप्तमं हरिदस्वस्य अष्टमं तु विभावसुः। नवमं दिनकरत् प्रोक्तं दशमं द्वादशात्मकः। एकादशं त्रिमूर्तिर्द्वादशं सूर्य एव च। द्वादशादित्यनामानि प्रातःकाले पठेन्नरः। दुःखप्रणाशनं चैव सर्वदुःखं च नश्यति। एकचक्रो रथो यस्य दिव्यः कनकभूषणः। समे भवतु सुप्रीतः पंचहस्तो दिवाकरः। आदित्यः प्रथमं नामं द्वितीयं तु दिवाकरः। तृतीयं भास्करः प्रोक्तं चतुर्थं तु प्रभाकरः। पंचमं तु सहस्रांशुः षष्ठं चैव त्रिलोचनः। सप्तमं हरिदस्वस्य अष्टमं तु विभावसुः। नवमं दिनकरत् प्रोक्तं दशमं द्वादशात्मकः। एकादशं त्रिमूर्तिर्द्वादशं सूर्य एव च। द्वादशादित्यनामानि प्रातःकाले पठेन्नरः। दुःखप्रणाशनं चैव सर्वदुःखं च नश्यति। एकचक्रो रथो यस्य दिव्यः कनकभूषणः। समे भवतु सुप्रीतः पंचहस्तो दिवाकरः। आदित्यः प्रथमं नामं द्वितीयं तु दिवाकरः। तृतीयं भास्करः प्रोक्तं चतुर्थं तु प्रभाकरः। पंचमं तु सहस्रांशुः षष्ठं चैव त्रिलोचनः। सप्तमं हरिदस्वस्य अष्टमं तु विभावसुः। नवमं दिनकरत् प्रोक्तं दशमं द्वादशात्मकः। एकादशं त्रिमूर्तिर्द्वादशं सूर्य एव च। द्वादशादित्यनामानि प्रातःकाले पठेन्नरः। दुःखप्रणाशनं चैव सर्वदुःखं च नश्यति। एकचक्रो रथो यस्य दिव्यः कनकभूषणः। समे भवतु सुप्रीतः पंचहस्तो दिवाकरः। आदित्यः प्रथमं नामं द्वितीयं तु दिवाकरः। तृतीयं भास्करः प्रोक्तं चतुर्थं तु प्रभाकरः। पंचमं तु सहस्रांशुः षष्ठं चैव त्रिलोचनः। सप्तमं हरिदस्वस्य अष्टमं तु विभावसुः। नवमं दिनकरत् प्रोक्तं दशमं द्वादशात्मकः। एकादशं त्रिमूर्तिर्द्वादशं सूर्य एव च। द्वादशादित्यनामानि प्रातःकाले पठेन्नरः। दुःखप्रणाशनं चैव सर्वदुःखं च नश्यति। एकचक्रो रथो यस्य दिव्यः कनकभूषणः। समे भवतु सुप्रीतः पंचहस्तो दिवाकरः। आदित्यः प्रथमं नामं द्वितीयं तु दिवाकरः। तृतीयं भास्करः प्रोक्तं चतुर्थं तु प्रभाकरः। पंचमं तु सहस्रांशुः षष्ठं चैव त्रिलोचनः। सप्तमं हरिदस्वस्य अष्टमं तु विभावसुः। नवमं दिनकरत् प्रोक्तं दशमं द्वादशात्मकः। एकादशं त्रिमूर्तिर्द्वादशं सूर्य एव च। द्वादशादित्यनामानि प्रातःकाले पठेन्नरः। दुःखप्रणाशनं चैव सर्वदुःखं च नश्यति। एकचक्रो रथो यस्य दिव्यः कनकभूषणः। समे भवतु सुप्रीतः पंचहस्तो दिवाकरः। आदित्यः प्रथमं नामं द्वितीयं तु दिवाकरः। तृतीयं भास्करः प्रोक्तं चतुर्थं तु प्रभाकरः। पंचमं तु सहस्रांशुः षष्ठं चैव त्रिलोचनः। सप्तमं हरिदस्वस्य अष्टमं तु विभावसुः। नवमं दिनकरत् प्रोक्तं दशमं द्वादशात्मकः। एकादशं त्रिमूर्तिर्
द्वादशं सूर्य एव च द्वादशादित्यनामानि प्रातःकाले पठेन्नरः दुःप्रणाशनं चैव सर्वदुःखं च नश्यति। एकचक्रो रथो यस्य दिव्यः कनकभूषणः समे भवतु सुप्रीतः पंचहस्तो दिवाकरः। आदित्यः प्रथमं नामं द्वितीयं तु दिवाकरः तृतीयं भास्करः प्रोक्तं चतुर्थं तु प्रभाकरः पंचमं तु सहस्रांशुः षष्ठं चैव त्रिलोचनः सप्तमं हरिदस्वस्य अष्टमं तु विभावसुः नवमं दिनकरत् प्रोक्तं दशमं द्वादशात्मकः एकादशं त्रिमूर्तिर्द्वादशं सूर्य एव च द्वादशादित्यनामानि प्रातःकाले पठेन्नरः दुःप्रणाशनं चैव सर्वदुःखं च नश्यति। एकचक्रो रथो यस्य दिव्यः कनकभूषणः समे भवतु सुप्रीतः पंचहस्तो दिवाकरः। आदित्यः प्रथमं नामं द्वितीयं तु दिवाकरः तृतीयं भास्करः प्रोक्तं चतुर्थं तु प्रभाकरः पंचमं तु सहस्रांशुः षष्ठं चैव त्रिलोचनः सप्तमं हरिदस्वस्य अष्टमं तु विभावसुः नवमं दिनकरत् प्रोक्तं दशमं द्वादशात्मकः एकादशं त्रिमूर्तिर्द्वादशं सूर्य एव च द्वादशादित्यनामानि प्रातःकाले पठेन्नरः दुःप्रणाशनं चैव सर्वदुःखं च नश्यति। एकचक्रो रथो यस्य दिव्यः कनकभूषणः समे भवतु सुप्रीतः पंचहस्तो दिवाकरः। आदित्यः प्रथमं नामं द्वितीयं तु दिवाकरः तृतीयं भास्करः प्रोक्तं चतुर्थं तु प्रभाकरः पंचमं तु सहस्रांशुः षष्ठं चैव त्रिलोचनः सप्तमं हरिदस्वस्य अष्टमं तु विभावसुः नवमं दिनकरत् प्रोक्तं दशमं द्वादशात्मकः एकादशं त्रिमूर्तिर्द्वादशं सूर्य एव च द्वादशादित्यनामानि प्रातःकाले पठेन्नरः दुःप्रणाशनं चैव सर्वदुःखं च नश्यति। एकचक्रो रथो यस्य दिव्यः कनकभूषणः समे भवतु सुप्रीतः पंचहस्तो दिवाकरः। आदित्यः प्रथमं नामं द्वितीयं तु दिवाकरः तृतीयं भास्करः प्रोक्तं चतुर्थं तु प्रभाकरः पंचमं तु सहस्रांशुः षष्ठं चैव त्रिलोचनः सप्तमं हरिदस्वस्य अष्टमं तु विभावसुः नवमं दिनकरत् प्रोक्तं दशमं द्वादशात्मकः एकादशं त्रिमूर्तिर्द्वादशं सूर्य एव च द्वादशादित्यनामानि प्रातःकाले पठेन्नरः दुःप्रणाशनं चैव सर्वदुःखं च नश्यति। एकचक्रो रथो यस्य दिव्यः कनकभूषणः समे भवतु सुप्रीतः पंचहस्तो दिवाकरः। आदित्यः प्रथमं नामं द्वितीयं तु दिवाकरः तृतीयं भास्करः प्रोक्तं चतुर्थं तु प्रभाकरः पंचमं तु सहस्रांशुः षष्ठं चैव त्रिलोचनः सप्तमं हरिदस्वस्य अष्टमं तु विभावसुः नवमं दिनकरत् प्रोक्तं दशमं द्वादशात्मकः एकादशं त्रिमूर्तिर्द्वादशं सूर्य एव च द्वादशादित्यनामानि प्रातःकाले पठेन्नरः दुःप्रणाशनं चैव सर्वदुःखं च नश्यति। एकचक्रो रथो यस्य दिव्यः कनकभूषणः समे भवतु सुप्रीतः पंचहस्तो दिवाकरः। आदित्यः प्रथमं नामं द्वितीयं तु दिवाकरः तृतीयं भास्करः प्रोक्तं चतुर्थं तु प्रभाकरः पंचमं तु सहस्रांशुः षष्ठं चैव त्रिलोचनः सप्तमं हरिदस्वस्य अष्टमं तु विभावसुः नवमं दिनकरत् प्रोक्तं
दशमं द्वादशात्मकः एकादशं त्रिमूर्तिर्द्वादशं सूर्य एव च द्वादशादित्यनामानि प्रातःकाले पठेन्नरः दुःखप्रणाशनं चैव सर्वदुःखं च नश्यति एकचक्रो रथो यस्य दिव्यः कनकभूषणः समे भवतु सुप्रीतः पंचहस्तो दिवाकरः आदित्यः प्रथमं नामं द्वितीयं तु दिवाकरः तृतीयं भास्करः प्रोक्तं चतुर्थं तु प्रभाकरः पंचमं तु सहस्रांशुः षष्ठं चैव त्रिलोचनः सप्तमं हरिदस्वस्य अष्टमं तु विभावसुः नवमं दिनकरत्प्रोक्तं दशमं द्वादशात्मकः एकादशं त्रिमूर्तिर्द्वादशं सूर्य एव च द्वादशादित्यनामानि प्रातःकाले पठेन्नरः दुःखप्रणाशनं चैव सर्वदुःखं च नश्यति एकचक्रो रथो यस्य दिव्यः कनकभूषणः समे भवतु सुप्रीतः पंचहस्तो दिवाकरः आदित्यः प्रथमं नामं द्वितीयं तु दिवाकरः तृतीयं भास्करः प्रोक्तं चतुर्थं तु प्रभाकरः पंचमं तु सहस्रांशुः षष्ठं चैव त्रिलोचनः सप्तमं हरिदस्वस्य अष्टमं तु विभावसुः नवमं दिनकरत्प्रोक्तं दशमं द्वादशात्मकः एकादशं त्रिमूर्तिर्द्वादशं सूर्य एव च द्वादशादित्यनामानि प्रातःकाले पठेन्नरः दुःखप्रणाशनं चैव सर्वदुःखं च नश्यति एकचक्रो रथो यस्य दिव्यः कनकभूषणः समे भवतु सुप्रीतः पंचहस्तो दिवाकरः आदित्यः प्रथमं नामं द्वितीयं तु दिवाकरः तृतीयं भास्करः प्रोक्तं चतुर्थं तु प्रभाकरः पंचमं तु सहस्रांशुः षष्ठं चैव त्रिलोचनः सप्तमं हरिदस्वस्य अष्टमं तु विभावसुः नवमं दिनकरत्प्रोक्तं दशमं द्वादशात्मकः एकादशं त्रिमूर्तिर्द्वादशं सूर्य एव च द्वादशादित्यनामानि प्रातःकाले पठेन्नरः दुःखप्रणाशनं चैव सर्वदुःखं च नश्यति इति श्री आदित्य द्वादशनाम स्तोत्रम् श्री सूर्यार्पणमस्तु। ओम श्री सूर्यदेवाय नमः।